स कस्त्वं भो हेतुश्चागमनेत्रकः स शोक इव कस्मात्मन् दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादायि मे धनम् वनमभ्यागतो दुःखी बन्धुभिः सोऽहन्न वेद्मि पुत्राणाम् कुशलाकुशलात्मिकाम् प्रवृत्तिम् सजनानाम् च दाराणाम् चात्र संस्थितः किन्नु तेषाम् गृहे क्षेममक्षेमम् किन्नु साम्प्रतम् कथन्ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः राजोवाच यैर्निरस्तो भवाम् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किम् भवतस्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किम् करोमि न बध्नाति मम निष्ठुरताम् मनः